गणेश अवतार स्तोत्रम्। अंगिरस उवाच अनन्तावताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवतारांश तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सुरासुरहन्ता सा सिंहवाहनः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता सा आकुवाहनः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आघुवाहनः स्मृतः। गजाननः स विज्ञेयः साङ्ख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः। लम्बोदरावतारो वै क्रोधासुरनिबर्हणः आकुगः शक्तिब्रह्मा शान्तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्छायं सौरमात्मधरः स्मृतः। विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता सा विष्णुब्रह्मेति वाचकः। धूम्रवर्णावतारश्च भीमानासुरनाशकः आकुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतोष्टौ ते मया प्रोक्ता गणेशांस विनायकाः येषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः। स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्चाष्टौ विघ्नहरणा स्मृताः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति हि। माया तत्र स्वयं लीना भविष्यति सुपुत्रका संयोगे मौनभावश्च समाधिः प्राप्यते जनैः। अयोगे गणराजस्य भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्मा निर्धृतिः प्राप्यते परा। योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता। नानाशान्तिप्रमोदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्मसुपुत्रका न योगात् परमं ब्रह्मा ब्रह्मभूतेन लभ्यते। एतदेव परं गुह्यं कथितं वत्सते किलं भज त्वं सर्वभावेन गणेशं ब्रह्मनायकं। पुत्रपौत्रादिप्रदं स्तोत्रम् इदं शोकविनाशनं धनधान्यसमृद्ध्यादिप्रदं भाविन संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः। इति श्रीमुद्गलपुराणे गणेश अवतारस्तोत्रं सम्पूर्णम्।